ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणस्य तत्र अवान्तरप्रकरणं शैशिकप्रकरणं पठन्तः स्मः। अस्मिन् शैशिके प्रकरणे अस्य शैशिकप्रकरणस्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे वयं सर्वादौ तावत् जनपदतदवध्योश्च इति सूत्रं पठितवन्तः। तत्र यद्यपि विगतपाठे जनपदतदवध्योश्च इत्यस्य सूत्रस्य तत्र आरम्भः कृतः आसीत्, परन्तु गतपाठे तस्य अर्थः उदाहरणञ्च अस्माभिः दृष्टं। नाम जनपदवाचकः यः शब्दः तदवधिवाचकश्च यः शब्दः जनपदवाचिनः तदवधिवाचिनश्च वृद्धात्, अपि च सः वृद्धसंज्ञकः अपि भवति, तस्मात् वुञ् प्रत्ययः स्यात् इति अर्थः तस्य दृष्टः। आदर्शकः, त्रैगर्तकः इत्यादीनि रूपाणि साधितानि। तदनन्तरं सूत्रं तत्र पठितम् अवृद्धादपि बहुवचनविषयात् इति। तत्र अवृद्धात् वृद्धाच्च जनपदतदवधिवाचिनः बहुवचनविषयात् प्रातिपदिकात् वुञ् प्रत्ययः स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। तत्रोक्तं वृद्धात् अणः अवृद्धात् अणः वृद्धाच्च छस्य अपवादः अयं भवति। तत्र अवृद्धात् जनपदात् आङ्गकः इति रूपं साधितम्। अवृद्धात् जनपदावधेः आजमीढकः इति रूपं साधितम्। वृद्धात् जनपदात् दार्वकः इति रूपं साधितम्। वृद्धात् जनपदावधेः कालञ्जरकः इति रूपं साधितम्। विषयग्रहणविषये विशेषेण तत्र ग्रन्थकारेण उक्तं यत् एकशेषेण बहुत्वे मा भूत् इति। ततः वर्तनी च वर्तनी च वर्तनी च वर्तन्यः तासु भवः वार्तनः इत्येव तत्र भवति इति। ततः अग्रिमं सूत्रम् अस्माभिः पठितं कच्छाग्निवक्त्रवर्तोत्तरपदात् इति। तत्र देशवाचिनः वृद्धात् अवृद्धात् च वुञ् स्यात्। कस्मात्? यः शब्दः कच्छोत्तरपदः अग्न्युत्तरपदः वक्त्रोत्तरपदः वर्तोत्तरपदश्च भवति तस्मात्। तत्र क्रमशः अस्माभिः दारुकच्छकः, काण्डाग्नकः, सैन्धुवक्त्रकः, बाहुवर्तकः इत्यादीनि रूपाणि साधितानि। तदनन्तरं सूत्रं पठितं धूमादिभ्यश्च। धूमादिगणे ये शब्दाः पठिताः तेषां पाठः कृतः। तदा धूमादिगणे पठिताः शब्दाः ये देशवाचकाः तेभ्यः वुञ् प्रत्ययः स्यात् इति अर्थः ज्ञातः। धौमकः, तैर्यकः इति रूपद्वयं साधितं तत्र। ततः परं नगरात् कुत्सनप्रावीण्ययोः इति सूत्रं पठितं। तत्र नगरशब्दात् वुञ् स्यात् कुत्सने प्रावीण्ये च गम्ये इति तस्य अर्थः दृष्टः। नागरश्चौरः शिल्पी वा इति उदाहरणं तत्र नागरकः इति उदाहरणं तत्र अस्माभिः साधितं। ततः
कुत्सने इति किं नागराः ब्राह्मणाः इति नाम यत्र कुत्सनार्थः वा शिल्पार्थो वा न भवति, शिल्प्यर्थो वा न भवति, तत्र तु अयं वै न भवति इति, अणैव भवति इति। ततः सूत्रम् अग्रिमम् अस्माभिः पठितम् अरण्यान् मनुष्ये इति। नाम अरण्ये इत्यस्मात् शब्दात् मनुष्ये अभिधेये शैशिकः वुञ् प्रत्ययः भवति। अरण्यान्नः इति यत्पूर्वं वार्तिकं पठितं तस्य अयम् अपवादः। वार्तिककारेण तत्र पुनः उक्तं यत् सूत्रे पथ्यध्यायन्यायविहारमनुष्यहस्तिष्विति वाच्यम् इति वक्तव्यम् इति। तेन आरण्यकः पन्थः, आरण्यकः अध्यायः, आरण्यकः न्यायः, आरण्यकः विहारः, आरण्यकः मनुष्यः, आरण्यकः हस्ती इत्यादीनि रूपाणि यथा लभ्येरन्। तदनन्तरं वागोमयेषु इति वार्तिकम् अस्माभिः पठितम्। ततः आरण्यकाः आरण्याः वा गोमयाः इति तत्र उदाहरणं दृष्टम्। विकल्पेन आरण्यकाः इत्यपि उदाहरणं भवति, आरण्याः इत्यपि उदाहरणं तत्र सम्भवति इति अस्माभिः तत्र पठितम्। एतावान् विषयः गतपाठे अस्माभिः दृष्टः पठितः। अधुना तावत् वयं गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः का आसीत् तामपि पश्यामः। आरण्यक इति पन्थाः अध्यायो न्यायो विहारो मनुष्यो हस्ती वा इति तावदेव। ततश्च तत्र गोमयेष्विति वार्तिकमिदम् एतावद् उक्तवान् सः व्याख्याता। इतः अग्रे व्याख्या अनुसरणीया वर्तते, सूत्रमेव तत्र अग्रे भवति। एवम् आसीत् एषः नवमः पाठः शैशिकप्रकरणस्य। अधुना तावत् दशमः पाठः शैशिकप्रकरणस्य तत्र आरब्धः भवति। दशमे पाठे अस्मिन् तत्र अग्रे सूत्रं वयम् आरभामहे। सूत्रं भवति विभाषा कुरुयुगन्धराभ्याम् इति। तत्र विभाषा इति प्रथमं पदं भवति। कुरुयुगन्धराभ्याम् विभाषा इति प्रथमाविभक्तेः एकवचनान्तं भवति। कुरुयुगन्धराभ्याम् इति पञ्चमी विभक्तेः द्विवचनं भवति। एवं किल कुरुश्च युगन्धरश्च कुरुयुगन्धरौ ताभ्यां कुरुयुगन्धराभ्याम् एवं रीत्या प्रकृते विग्रहः ज्ञेयः। धन्वयोपधाद्वुञ् इत्यस्मात् वुञ् इत्यनुवर्तते। ओर्देशे ठञ् इत्यस्मात् ठञ् देशे ठञ् देशे इति अनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा एते च अधिकाराः प्रकृते लभ्यन्ते। ततः अग्रे किं कथयति व्याख्याता पश्यामः। कश्च सूत्रार्थः कथयति कुरुयुगन्धरौ जनपदौ नाम एतौ द्वौ जनपदौ स्तः। अवृद्धाभ्यामपि ताभ्याम् अवृद्धादपि बहुवचनविषयात् इति नित्यं प्राप्ते विकल्पः नाम अयं विकल्पः भवति। तावदेव। एतावदेव उक्त्वा अग्रिमं सूत्रं प्रविष्टवान् व्याख्याता। वयं तु तावत् तत्र
सूत्रार्थम् उदाहरणं चापि साधयामः। तत्र शेषपूर्णेन मूले सूत्रार्थः उक्तः कः उञ् तावदेव न विभाषा युगन्धरा विभाषा कुरु युगन्धराभ्यां पुञ् नाम तर्हि सूत्रार्थः कः जनपदवाची कुरुशब्दः अपि च युगन्धरशब्दः यः वर्तते ताभ्यां शैशिकेष्वर्थेषु विवक्षितेषु विकल्पेन मुञ् इति प्रत्ययः भवति इति। अतः उदाह्रियते तत्र कौरवकः कौरवः यौगन्धरकः यौगन्धरः इति। तर्हि कथं विग्रहः कुरुषु भवः जातो वा एवं खलु युगन्धरेषु भवः जातो वा इति उभयत्रापि विग्रहः ज्ञेयः। कुरु इत्यस्मात् शब्दात् वुञ् प्रत्यये तत्र तदेव आदिवृद्धिः उकारस्य गुणः। कौरो वु इत्यस्य अकादेशः कौरो अक कौरो इत्यत्र ओकारस्य अवादेशः कौरव अक कौरवक सुप्रत्ययः सस्य ऋत्विसर्गे सति कौरवकः इति रूपं तत्र सिद्धं भवति। इति तु वुञः पक्षे रूपम् अणः पक्षे रूपं कौरवः इति भवति। कुरु अण आदिवृद्धिः गुणः अवादेशः कौरव सुप्रत्ययः तस्य विसर्गा ऋत्वविसर्गादिकं विधाय कौरवः इति प्रयोगः भवति तत्र सिद्धः। समीचीनम्। ततः एतावानेव विशेषः एतत् सूत्रगतः वर्तते। इदानीम् अग्रिमं सूत्रं पठ्यते। मद्रवृज्योः कन् इति तत्रोच्यते। नाम आदौ पदच्छेदः द्रष्टव्यः। मद्रवृज्योः इति तत्र षष्ठी भवति। पञ्चम्यर्थे षष्ठी एषा भवति। कन् इति प्रथमान्तं भवति। कथं मद्रवृज्योः इत्यस्य विग्रहः कर्तव्यः इति चेत् मद्रश्च मद्रश्च वृजिश्च वृजिः मद्रवृजी इतरेतर योगद्वन्द्वः भवति। तयोः मद्रवृज्योः इति। समीचीनम्। ओर्देशे ठञ् इत्यस्मात् देशे इत्यनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वमपि लभ्यते। एवं किल। तत्र देशवाचकः अथवा जनपदवाचकः यः शब्दः मद्रः अपि च वृजि इति शब्दः ताभ्यां शैशिकः कन् इति प्रत्ययः भवति। एवं किल। कथयति अग्रे व्याख्याता तत्र कथयति मद्रो वृजिश्च जनपदविशेषः जनपदभूयोपवादः इति। एवं किल। नाम जनपदतदवध्योश्च इत्यनेन सूत्रेण उञ्यः प्राप्तः आसीत् येन यः तस्य उञ्यः अयम् अपवादो भवति। एतेन कन् इति प्रत्ययः एव भवति। अतः तत्र विग्रहः ज्ञेयः। मूले किं कथयति? मूले कथयति जनपदमुञोपवादः। सत्यम्, अस्तु। आम्, उदाहरति
विग्रहम् अपि दर्शयति। मद्रेषु जातः मद्रकः, एवं किल। अतः मद्र इति शब्दात् प्रकृते तत्र जातः इत्यस्मिन् अर्थे, शैशिके अर्थे उञ् प्राप्तः, परन्तु उञं प्रबाध्य प्रकृते कन् भवति, अतः मद्रकः इत्युच्यते। एवमेव वृजिषु जातः, वृजि अपरः शब्दः वृजि इति शब्दः खलु पठितः, अतः वृजिषु जातः वृजिकः इति तत्र रूपम् अस्माभिः साध्यते। वृजिशब्दात् कनि सति वृजिकः इति रूपं भवति। समीचीनं। ततश्च अग्रे अस्माभिः एतावानेव विशेषः अस्मिन् सूत्रे आसीत्। अग्रिमं सूत्रम् अधुना पठनीयम्। अग्रिमं सूत्रं वर्तते कोपधादण् इति। तत्र पदच्छेदः कोपधात् इति प्रथमं पदं भवति, पञ्चमी विभक्तेः एकवचनं तत्र भवति। अण् इति प्रथमान्तं भवति, एवं किल। कः उपधा यस्य अथवा ककारः उपधा यस्य सः कोपधः, तस्मात् कोपधात् अण् इति। ओर्देशे ठञ् इत्यस्मात् देशे इत्यनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति लभ्यते। किं कथयति, देशवाचिभ्यः अण्, नाम तादृशाः शब्दाः देशवाचकाः ये कोपधाः वर्तन्ते तेभ्यः अण् प्रत्ययो भवति इति सूत्रस्य अर्थः। सः कः, शैशिकः अण् इति मूले उक्तम्, एवं किल। तत्र उदाह्रियते किं, माहिषिकः। व्याख्याता कथयति, माहिषिको नाम जनपदः, तत्र भवः इत्यस्मिन् अर्थे अण् प्रत्ययः। माहिषिक इति शब्दः देशवाचकः कोपधश्च इति वयं जानीमः, अतः माहिषिकः इति रूपं तत्र सिद्धं भवति। तत्र भवः माहिषिकः इति सिद्ध्यति। कथयति व्याख्याता, प्रस्थोत्तरपद, पूर्वं सूत्रं पठितं खलु, प्रस्थोत्तरपदपलद्यादिकोपधादण् इति, एवं खलु। कथयति इत्यादिना सिद्धे जनपदमुञ्यबाधनार्थम् इदं, नाम यद्यपि प्रस्थोत्तरपदपलद्यादिकोपधादण् इत्यनेन एव प्रकृते अण् वक्तुं शक्यते स्म खलु, यतः तत्र अस्माभिः कोपधादपि अण्, कोपधात् तत्रापि अण् अस्माभिः पठितः एव इति चेत् तत्र प्रस्थोत्तरपदपलद्यादिकोपधादण् इत्यस्य अणः अपवादः तत्र वुञ् भवति। अवृद्धादपि बहुवचनविषयात् इत्यनेन प्राप्यमाणः यः वुञ्, तस्यापि बाधः भवतु इति तदर्थं प्रकृते कोपधादण् इत्यस्य सूत्रस्य आरम्भस्य प्रयोजनम् अस्ति इति। अतः तत्र प्रस्थोत्तरपदपलद्यादिकोपधादण् इत्यनेनैव सर्वं सिद्ध्यति इति तु शङ्कनीयं। नाम इत्यनेन एव सूत्रेण कोपधादपि अण् सिद्ध्यति इति तु न शङ्कनीयम्। समीचीनम्। ततः च परम् एतावानेव विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् इतः परं पठनीयम्। अग्रिमं सूत्रं भवति एवं, कच्छादिभ्यश्च इति। तत्र कच्छ आदिः येषां ते कच्छादयः, तेभ्यः कच्छादिभ्यः पञ्चमी विभक्तेः बहुवचनान्तं रूपं भवति। च इति अव्ययपदं भवति। कच्छादिगणः कश्चन तत्
गणे ये शब्दाः सन्ति तेषामपि पाठं कुर्मः। आदौ अत्र किं किम् अनुवर्तते तत् पश्यामः। ओर्देशे ठञ् इत्यस्मात् तद् ठञ् देशे इति अनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एतावत् सर्वम् अपि प्रकृते लभ्यते। समीचीनं। ततश्च तत्र गणे ये शब्दाः वर्तन्ते तान् शब्दान् एकवारं पठामः, ततः सूत्रार्थमपि पश्यामः। सूत्रार्थः यद्यपि स्पष्टः एव। गणे शब्दाः एते वर्तन्ते: कच्छ, सिन्धु, वर्णु, गन्धार, मधुमत्, कम्बोज, कश्मीर, साल्व, कुरु, अनुषण्ड, द्वीप, अनूप, अजवाह, विजापक, कलूतर, रङ्कु। एते शब्दाः कच्छादिगणे पठिताः वर्तन्ते। व्याख्याता कथयति: देशवाचिभ्योण् इति। एवं किल? कोपधादण इत्यस्मात् सूत्रात् अण् इत्यस्यापि अनुवर्तनम् अत्र विधेयम्। अतः प्रकृते ततः अग्रे मूले इतोपि कथयति: वुञादेः अपवादः इति। वुञादयः ये अन्ये प्रत्ययाः अत्र प्राप्ताः भवन्ति तेषाम् अयम् अपवादः इति। अयम् अण्। तर्हि तत्र उदाह्रियते किम्? कच्छः, सैन्धवः इति उदाहरणद्वयं, काच्छः, सैन्धवः इति उदाहरणद्वयं तत्र उपस्थाप्यते। कथयति: ओर्देशे ठञोपवादः। ओर्देशे ठञ् इत्यनेन यः ठञ् प्राप्यते तस्यापि अपवादः। अतः एव तत्र मूले उक्तं वुञादेः अपवादः, नाम वुञ् ठञ् एतादृशानाम् अयम् अपवादः भवति। यतः उकारान्ताः अपि शब्दाः अत्र वर्तन्ते खलु गणे, तेभ्यः ओर्देशे ठञ् इत्यनेन ठञ् प्राप्तः, अन्येभ्यः वुञ् इति प्राप्तः। अतः द्वयोः एतादृशयोः अनयोः अथवा एतादृशानां ये पूर्वं पठिताः प्रत्ययाः तेषां येषामपि अत्र गणे पठितेभ्यः शब्देभ्यः प्राप्तिः जायमाना अस्ति प्रत्ययस्य, तेषां सर्वेषां तस्य सर्वस्यापि प्रत्ययस्य बाधः एतेन क्रियते, अण एव भवति इति। अतः काच्छः कथं विग्रहः? कच्छेषु जातः। एवं खलु? सौराष्ट्रप्रान्ते जनपदविशेषः कच्छः इति। तर्हि कच्छेषु जातः काच्छः। कच्छ इति शब्दात् अणप्रत्ययः आदिवृत्तिः कच्छ अण, अकारलोपः काच्छ सुप्रत्ययः, सस्य ऋत्वविसर्गे सति काच्छः इति रूपं तत्र सिद्ध्यति। एवमेव सैन्धवः इत्यपि तस्य विग्रहः कथं? सिन्धुषु जातः। प्रकृते उकारान्तः अस्ति, अतः अत्रापि ओर्देशे ठञ् इत्यनेन ठञ् प्राप्तः, परन्तु तन् ठञ् प्रबाध्य प्रकृते अणेव भवति। आदिवृत्तिः गुणः सैन्धो अवादेशः सैन्धव सैन्धव सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सैन्धवः इति रूपं भवति तत्र सिद्धम्। एतावान् विशेषः एतत् सूत्रगतः वर्तते। ततः अग्रिमं सूत्रम् अधुना आरभामहे। अग्रिमं सूत्रं भवति मनुष्यतत्स्थयोर्वुञ् इति। तत्र सूत्रे द्वे पदे स्तः।
मनुष्यतत्स्थयोः सप्तमी विभक्तिः भवति, द्विवचनं च तत्र भवति। वुञ् वुञ् इति प्रथमा विभक्तेः एकवचनं भवति। विग्रहः मनुष्यश्च तत्स्थश्च, मनुष्यतत्स्थौ तयोः मनुष्यतत्स्थयोः इति तत्र उच्यते विग्रहः। सप्तम्यन्तम् इत्युक्तमेव। तत्स्थ इत्यस्मिन् शब्दे अपि विग्रहः अत्र ज्ञेयः। तस्मिन् तिष्ठति इति तत्स्थः। तच्छब्दाच्च प्रकृते कः ग्राह्यः इति चेत् मनुष्यः एव ग्राह्यः। तस्मिन् तिष्ठति इति तत्स्थः। एवं खलु। अतः प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं। कच्छादिभ्यश्च इत्यनेन कच्छादिभ्यः इति अनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वमपि प्रकृते लभ्यते। एवं खलु। तदेव व्याख्याता कथयति कच्छादिभ्येत्यनुवर्तते। तदाह कच्छादीति मूले पश्यन्तु। कच्छाद्यणोपपादः नाम कच्छादिभ्यश्च कच्छादिगणे पठितेभ्यः शब्देभ्यः यः अणप्रत्ययः विहितः तस्य अणः अयम् अपवादः भवति। समीचीनं। नाम कच्छादिषु यः जातः अथवा यः भवः सः यदि मनुष्यः वर्तते अथवा मनुष्यस्थः वर्तते, सः यदि मनुष्यः वर्तते तत्स्थः च यदि वर्तते तर्हि तत्र अणन परन्तु वुञ् भविष्यति। अतः एव अग्रे उदाहरति। किमुदाहरति चेत् कच्छे जातादिः काच्छको मनुष्यः इति। एवं खलु। कच्छे यः जातः सः कः मनुष्यः यदि विवक्षितः तर्हि प्रकृते कच्छशब्दात् अणन परन्तु वुञ् एव। आदिवृद्धिः अलोपः अकादेशः इत्यादिकं सर्वं विधाय काच्छ अक काच्छक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति काच्छकः इति प्रयोगः तत्र भवति सिद्धः। समीचीनम्। अग्रे कथयति काच्छकं हसितम् इति। एवं खलु। मनुष्याभिधेयस्य तु उदाहरणं दत्तं। काच्छकं हसितम् अर्थात् तत्स्थम् इत्यस्य कः अर्थः? तस्मिन् तिष्ठति इति तत्स्थं। तस्मिन् कस्मिन्? तस्मिन् मनुष्ये। सः मनुष्यः क्वत्यः इति चेत् कच्छदेशीयः। अतः कच्छदेशीयः यः मनुष्यः तस्मिन् मनुष्ये यः हासः भवति सः हासः यदि विवक्षितः भवति तर्हि तस्मिन् अर्थे अपि प्रकृते कच्छादिभ्यश्च इत्यनेन प्राप्तस्य अणः बाधः एतेन वुञा भवति। अतः तत्र कच्छशब्दात् वुञि सति काच्छकम् इत्येव रूपं भवति, इत्येव रूपं लभ्यते। परन्तु तस्य अर्थः किञ्चित् भिद्यते। नाम अर्थः तस्य किञ्चित् भिन्नः भवति। अतः काच्छकम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। अतः एवं रीत्या अर्थभेदे सति
तत्र स्पष्टता ज्ञातव्या। नाम कस्मिन् अर्थे अणैव, कस्मिंश्च अर्थे अणं प्रबाध्य तत्र ऊञ् भवति इति कच्छादिभ्यः। अग्रे मूले प्रत्युदाहरणम् उच्यते। किं मनुष्ये इति किं काच्छो गौः। यदि मनुष्यवाचकः नास्ति, तत्स्थश्च नास्ति यदि, तर्हि तु ऊञ् न, तर्हि तु अणेव। अतः तत्र काच्छो गौः इति अणप्रत्ययेन सिद्ध्यति रूपम्। सम्यक्। इति एतावान् विषयः एतत् सूत्रगतः वर्तते। अधुना अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवम्। अपदातौ साल्वात् इति। अस्मिन् सूत्रे द्वे पदे स्तः। एकं पदं तावत् अपदातौ इति। सप्तमी विभक्तेः एकवचनं भवति। साल्वात् इति पञ्चमी विभक्तेः एकवचनं भवति। सम्यक्। अपदातौ इत्यस्य विग्रहः ज्ञेयः। पद्भ्याम् अतति, नैरन्तर्येण गच्छति इति पदातिः। समीचीनम्। न पदातिः अपदातिः तस्मिन् अपदातौ। पदातिः इति शब्दः भवद्भिः श्रुतः स्यात्। अतः पद्भ्यां यः गमनं करोति, यः चलति, सः पदातिः इत्युच्यते। प्रकृते न पदातिः अपदातिः तस्मिन् अपदातौ एवं विग्रहः ज्ञेयः। प्रकृतसूत्रं प्रति शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वं लभ्यते। ततः मनुष्यतत्स्थयोर्वुञ् इत्यस्मात् सूत्रात् नाम मनुष्यतत्स्थयोर्वुञ् इत्यस्यापि अनुवर्तनं भवति। अस्तु, पश्यामः। प्रकृते सूत्रार्थं दृष्ट्वा ज्ञास्यते। व्याख्यात्रा नोक्तं सामान्यत्वात् मूले पश्यामः। कथयति। साल्वशब्दस्य कच्छादित्वात् ऊञ् सिद्धे नियमार्थम् इदम्। आमां सत्यं। मनुष्यतत्स्थयोर्वुञ् इति अस्य समग्रस्यापि अत्र अनुवर्तनं ग्राह्यम्। एवं किल। साल्वशब्दः यः वर्तते, सः साल्वशब्दः कच्छादिगणे पठितः। समीचीनम्। अतः कच्छादिगणे पाठसामर्थ्यादेव ऊञ् प्रत्ययः प्रकृते सिद्धः भवति। सिद्धे नियमार्थम् इदं। नाम अत्र नियमः क्रियते। कः? अपदातौ एव इति। एवं खलु। नाम अपदातौ अर्थे गम्यमाने एव तत्र साल्वशब्दात् ऊञ् प्रत्ययः भवति इति। यदि तु सः पदातिः मनुष्यवाचकः, तर्हि तु ऊञ् प्रत्ययः न इति। तर्हि तदेव व्याख्याता अपि कथयति नियमार्थमिदं। साल्वाच्चेत् पदातौ, साल्वाच्चेत् अपदातौ एव इति नियमार्थम् इत्यर्थः। तर्हि तत्र उदाह्रियते साल्वको ब्राह्मणः इति। ब्राह्मणः पदातिः नास्ति तत्रत्यः, पद्भ्यां न गच्छति। पुरा भवति स्म खलु। नाम अत्र विशेषः कः? पदातयः ये भवन्ति स्म ते समाजे केचन जनाः, यथा सैनिकाः, कृषकाः अथवा अन्ये।
ब्राह्मणः पदातिः नाम गृहे तु प्रचलति, परन्तु प्राधान्येन सः पद्भ्यां गमनं न करोति। यथा राजा यदि ब्राह्मणम् आह्वयति तर्हि तस्य आनयनाय शिबिकां प्रेषयति, शिबिकाविशेषम् अथवा रथविशेषः, तस्मिन् आरुह्य सः राजभवनं प्रति अथवा तत्र तत्र वेदोपदेशाय गच्छति स्म। तथा सम्माननं ब्राह्मणस्य भवति स्म। अतः सः पदातिः न गच्छति, सः अपदातिः वर्तते। कः? ब्राह्मणः अपदातिः वर्तते इति कृत्वैव साल्व इति जनपदवाचकात् शब्दात् तत्र ङुय् प्रत्ययः तदा एव भवति यदि अपदातिः कश्चन तत्र विवक्षितः भवति, अन्यथा न। अन्यथा तु तत्र अण एव भविष्यति। तच्च प्रत्युदाहरति अग्रे। किम्? अपदातौ किं साल्वः पदातिर्व्रजति इति। नाम साल्वः, साल्वदेशे यः भवः सः पदातिः वर्तते, नाम पद्भ्यां गच्छन् अस्ति, व्रजति, गच्छति इत्यर्थः। अतः प्रकृते तत्र अस्मै नियमाय इदं सूत्रम् उक्तं वर्तते। नाम वुञ् कदा? वुञ् तदैव साल्वशब्दात् यदि अपदादिः ब्राह्मणादिः कश्चन विवक्षितः। यदि तु कश्चन तत्रत्यः पदातिः वर्तते तदा तु अण एव। अतः तदा तु तत्र साल्वः इत्येव प्रयोगः भवति इत्यर्थः। एवं खलु? इति प्रकृते विशेषः अस्य सूत्रस्य प्रयोजनम् इदं भवति। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति गोयवाग्वोश्च इति। तत्र गोयवाग्वोः इति एकं पदं वर्तते, च इति अव्ययपदं वर्तते। गोयवाग्वोः इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति, द्विवचनान्तं भवति। च इति तु अव्ययम् अस्त्येव। समीचीनं। तत्र गौश्च यवागूश्च, गोशब्दः स्त्रीलिङ्गे अपि भवति पुल्लिङ्गे अपि भवति, वयं जानीमः। गौश्च यवागूश्च, यवागू इति शब्दः स्त्रीलिङ्गे भवति इत्यपि वयं जानीमः। पूर्वं बहुधा तत्र उदाहरणेषु चर्चिता वर्तते, अर्थपूर्वकमपि चर्चा जाता वर्तते यवागूशब्दस्य। तर्हि किमुच्यते? गौश्च यवागूश्च, तयोः इतरेतरयोगद्वन्द्वः प्रकृते भवति गोयवाग्वौ इत्युच्यते। तयोः गोयवाग्वोः एवं रीत्या विग्रहः उच्यते। ओर्देशे ठञ् इत्यस्मात् सूत्रात् देशे, अपदातौ साल्वात् इत्यस्मात् साल्वात्, मनुष्यतत्स्थयोर्वुञ् इत्यस्मात् वुञ् इति अनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात् वा एतेषां च प्रकृते अधिकारः वर्तते एव। सम्यक्। तत्र व्याख्याता किं कथयति जातत्वादिना विवक्षितयोः इत्यर्थः इति। तत्र पश्यन्तु, मूले तु तावदेव उक्तं साल्वाद्वुञ्। तर्हि अर्थः कः अस्य ज्ञेयः इति चेत् गौः यवागूश्च यदि विवक्षितः भवति
तदा साल्व इति देशवाचकात् शब्दात् शैषिकः मुञ् इति प्रत्ययः भवति। एवं खलु? तदा वुञ् इति प्रत्ययः भवति इति। कस्मात्? साल्व इति शब्दात्। यतः अपदातौ तत्र अणप्रत्ययः भवति इति पूर्वसूत्रेण नियमः कृतः। पदातौ नैव अपदातौ एव तत्र वुञ् प्रत्ययः भवति इति नियमः कृतः। पदातौ तु अणप्रत्ययः भवति। तत्र पुनः नियमः क्रियते साल्वशब्दविषये एव। यदि साल्वदेशस्य गौः विवक्षितः अथवा साल्वदेशस्य यवागुः अपि विवक्षितः तदा अपि वुञ् भवतु इति। तदेव अग्रे कथ्यते। कच्छाद्यणोपपादः नाम कच्छादि अणः नाम कच्छादिभ्यश्च यः अण इत्यनेन यः अण उच्यते तस्य अयम् अपवादो भवति इति। सम्यक्। तर्हि उदाह्रियते। साल्वको गौः, साल्विका यवागुः। एवं किल? तर्हि तत्र साल्वेषु जातः गौः इति विग्रहः, साल्वेषु भवा अथवा साल्वेषु जाता यवागुः इति वा विग्रहः अन्यः कर्तव्यः, नाम अन्यस्मिन् उदाहरणे कर्तव्यः। तत्र साल्वशब्दात् वुञ् प्रत्ययः, पर्जन्यवल्लक्षणप्रत्यय आदिवृद्धिः, अकादेशः, वकारोत्तरवर्तिनः अकारस्य लोपः, साल्व साल्वक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति साल्वकः गौः इति रूपं तत्र सिद्धं भवति। साल्विका इत्यत्र तु साल्वक इति एतावत् सिद्ध्यति किल? टापि सति तत्र प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः इत्यनेन सूत्रेण तत्र इत्वं ककारात् पूर्वं विद्यमानस्य अकारस्य इत्वं साल्विका सुप्रत्ययः हल्ङ्याजना सोर्लोपः साल्विका इति रूपं सिद्धं भवति। एवं खलु? अग्रे उक्तं मूले साल्वम् अन्यत्। एवं खलु? यः गौः नास्ति, यवागुः नास्ति, ब्राह्मणोऽपि नास्ति, तर्हि तत्र तु अण एव भविष्यति। अतः साल्वम् अन्यत् किमपि वस्तु यत् साल्वदेशे जातम् इत्यादि शैषिक अर्थे विवक्षितं यदि, तर्हि तत्तु साल्वम् इत्येव। समीचीनम्। एतावान् विषयः एतत् सूत्रगतः प्रकृते भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति गर्तोत्तरपदाच्छः इति। तत्र सूत्रे द्वे पदे स्तः। प्रथमं पदं भवति गर्तोत्तरपदात् इति, पञ्चमी विभक्तेः एकवचनं तद् भवति। छः छः इति प्रथमाविभक्तेः एकवचनं भवति। गर्तः उत्तरपदं यस्य अथवा गर्त इति शब्दः उत्तरपदं यस्य तद् गर्तोत्तरपदं। तस्मात् गर्तोत्तरपदात् बहुव्रीहिः अत्र भवति। गर्तोत्तरपदात् इत्यत्र पञ्चमी विभक्तिः एकवचनं भवति इत्युक्तमेव। प्रकृते ओर्देशे ठञ् इत्यस्मात् सूत्रात् देशे इत्यनुवर्तते। अपदातौ साल्वात् इत्यस्मात् साल्वात् इति अनुवर्तते। ततः शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात् वा इति एतत् सर्वमपि अत्र लभ्यते। समीचीनम्। व्याख्याता किं कथयति तत् पश्यन्तु। देश इति नाम शेषपूर्णं।
देशवाचिनः इति यावत् मूले पश्यन्तु, गर्तोत्तरपदाच्छः देशे, तादृशः देशवाचकः शब्दः यः गर्तोत्तरपदः भवति, तादृशात् शब्दात् शैषिकः छप् प्रत्ययः भवति इति। तर्हि तत्र उदाह्रियते। वृकगर्तीयं कथयति अग्रे, वृकगर्तो नाम देशः। अयं देशवाचकः शब्दः गर्तोत्तरपदत्वं भजते। अस्य उत्तरपदं यद् वर्तते तद् गर्त इति वर्तते। एवं खलु। तत्र भवः नाम वृकगर्ते भवः यः, सः वृकगर्ती अथवा यत्किमपि तत्र भवति तद् वृकगर्तीयम् इति वा वृकगर्तीयः इत्यपि भवितुम् अर्हति। समीचीनम्। इदं गर्तोत्तरपदम् एकम् उदाहरणम् उपस्थाप्य ततः अग्रे उच्यते। व्याख्यातारं पश्यन्तु। ननु गर्ताच्छः इत्येतावता एव केवलगर्तशब्दस्य देशवाचित्वाभावात् गर्तोत्तरपदात् इति सिद्धे उत्तरपदग्रहणं व्यर्थम् इत्यतः आह। नाम कुतः उत्तरपदग्रहणं क्रियते सूत्रे गर्तोत्तरपदाच्छः, गर्ताच्छः इत्येव उच्यताम्। यतः गर्तशब्दवाचकः तु कश्चन देशविशेषः नास्ति, गर्तोत्तरवाचकः एव देशविशेषः भवति। अतः गर्ताच्छः इत्यनेनैव गर्तोत्तरपदस्य लाभः भविष्यति एव किल। अतः उत्तरपदग्रहणं कुतः? तस्य समाधानमुच्यते। किम्? उत्तरपदग्रहणं बहुच पूर्वनिरासार्थम् इति मूले उक्तं खलु। नाम प्रकृते बहुच प्रत्ययस्य निरासः नाम निवृत्तिः, नाम बहुच प्रत्यये सति अपि छप् प्रत्ययः यथा न स्यात् तदर्थम् उत्तरपदग्रहणं कृतम् अस्ति। अन्यथा गर्त इति शब्दस्य अथवा शब्दात् प्राक् बहुच इति प्रत्ययः यदि विधीयेत तर्हि बहु गर्त इत्यवस्थायां गर्तान्तत्वम् अस्य अस्ति। बहु गर्त इत्यस्य बहुच प्रत्ययं विधाय। ततः गर्ताच्छः इत्येव यदि सूत्रं कृतं तर्हि बहुगर्त इत्यस्मादपि छप् प्रत्ययः स्यात्। बहुगर्तीयम् इति अनिष्टः प्रयोगः स्यात्। अतः उत्तरपदग्रहणं सूत्रे कृतम्। उत्तरपदग्रहणसामर्थ्यात् तु वयं पश्यामः, बहुगर्त इत्यत्र गर्त इति शब्दः यः श्रूयते सः तस्य उत्तरपदत्वं नास्ति। यतः तत्र द्वयोः पदयोः समासः एव न जातः वर्तते। तत्र तु एकमेव प्रातिपदिकम् अस्ति गर्त, तस्य च बहुच इति प्रत्ययः विहितः वर्तते। स च तस्मात् परतः न पूर्वं प्राग् भवति इति। अतः एतादृशस्थितौ अपि यत्र केवला गर्तान्तता वर्तते न तु गर्तोत्तरपदत्वं वर्तते। अतः तादृशस्थलेपि प्रकृते छप् प्रत्ययः यथा न स्यात् तदर्थं तत्र उत्तरपदग्रहणं सूत्रे कृतं वर्तते। एतादृशः विचारः पूर्वमपि अस्माभिः पठितः वर्तते, भवन्तः स्मरेयुः। भवतु इति एतावान् विशेषः गर्तोत्तरपदाच्छः इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रकृते प्रविशामः।
अग्रिमं सूत्रं भवति तत्र एवं गहादिभ्यश्च इति। तत्र गहादिभ्यः इति पञ्चमी विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। तत्र गह आदिः येषां ते गहादयः तेभ्यः गहादिभ्यः इति विग्रहः उच्यते। गहादिः कश्चन महान् गणः। अतः तद्गणे ये शब्दाः सन्ति तेषां शब्दानाम् एकवारं दर्शनं कुर्मः, श्रवणं कुर्मः। तत्र कानिचन गणसूत्राणि अपि सन्ति, तानि अपि द्रक्ष्यामः। इत्थं भवति गहादिगणः। गह अन्तस्थ सम विषम मध्य मध्यन्दिनचरणे इति गणसूत्रम्। उत्तम अंग वंग मगध पूर्वपक्ष अपरपक्ष अधमशाखा उत्तमशाखा एकशाखा समानशाखा समानग्राम एकग्राम एकवृक्ष एकपलाश इष्वग्र इष्वनीक अवस्यन्दन कामप्रस्थ खाडायन काठेरणी लावेरणी सौमित्री शैशिरी आसुतु दैवशर्मी श्रौती आहिंसी आमित्री व्याडी वैजी आध्यश्वी आनृशंसी शौंघी आग्निशर्मी भौजी वाराटकी वाल्मीकि वाल्मीकि उभयोः भेदः अस्ति, पश्यन्तु। वाल्मीकि अत्र मकारात् परतः ह्रस्वः इकारः वर्तते, ककारात् च परतः दीर्घः ईकारः वर्तते। अपरत्र एवमपि पाठः दृश्यते। वाल्मीकि नाम मकारात् परतः दीर्घः ईकारः, ककारात् च परतः ह्रस्वः इकारः, एवमपि पाठः दृश्यते इत्यर्थः। अग्रे क्षैमवृद्धि आश्वत्थि औद्गाहमानि ऐकविन्दवी दन्ताग्र हंस तत्त्वग्र तन्त्वग्र उत्तर अन्तर अनन्तर। तदनन्तरं मुखपार्श्वतसोर्लोपः इति। ततः जनपरयोः कुक्च देवस्य च इति एतावान् शब्दसमूहः अस्मिन् गहादिगणे वर्तते। समीचीनम्। अर्थः कर्तव्यः। कः अर्थः? तत्र गहादिगणे पठिताः ये शब्दाः वर्तन्ते तेभ्यः शैषिकः छप् प्रत्ययः भवति। तत्र जातः तत्र भवः इत्यादिषु अर्थेषु। समीचीनम्। किं कथयति व्याख्याता? व्याख्याता साक्षात् उदाहरणेषु प्रविष्टः। मूले तु तावत् छ स्यात् तावदेव उक्तं, नाम छप् प्रत्ययः स्यात् इत्येव। तर्हि तत्र नाम प्रकृते देश नाम ओर्देशे ठञ् इत्यस्मात् देश इत्यस्य अनुवर्तनम् अधुना न भवति। कुतः? व्याख्यानात् भवतु। नाम प्रकृतगणे बहवः शब्दाः अदेशवाचकाः अपि सन्ति, अतः कारणात् देशे इति अत्र न सम्बध्यते। सम्यक्। केचन तु स्युः अपि। अतः एव तत्र व्याख्याता कथयति
गहीयः ततः कथयति गहो देशविशेषः इति कथयति। परन्तु भिन्नार्थोऽपि भवति। गहः इत्यस्य गुहा इत्यपि अर्थः भवति। अतः गहे जातः, गहे भवः इत्यादिषु अर्थेषु छप्रत्ययः एतेन सूत्रेण भवति। गहीयः इति रूपं सिद्धं भवति। एवमेव अन्तस्थः अन्तस्थीयः, समसमीयः, विषमविषमीयः, मध्यमध्यीयः इति अन्येभ्यः अपि शब्देभ्यः तत्र गणे पठितेभ्यः छप्रत्ययः वक्तुं शक्यः। तत्र गणसूत्रम् एकम् अस्माभिः श्रुतं किल, मुखपार्श्वतसोर्लोपश्च इति। तत्र व्याख्याता कथयति गहादिगणसूत्रम् इति, नाम गहादिगणे पठितम् इदं सूत्रं भवति। किं? मुखपार्श्वतसोर्लोपश्च। तत्र कथयति मुखपार्श्व इति लुप्तषष्ठीकं पदं, नाम मुखपार्श्व इति भिन्नम् एकं पदं वर्तते। तत्र षष्ठी लुप्ता वर्तते, तत्र षष्ठी विभक्तिः वर्तते, अर्थात् मुखपार्श्वतसयोः इति। अग्रे कथयति तसन्तयोः एतयोः, नाम मुखपार्श्वयोः तसोः, अर्थात् नाम मुखशब्दः यदा तसन्तः स्वीक्रियते, नाम तसि तस् प्रत्ययान्तः इत्यर्थः। अपि च पार्श्वशब्दः अपि यदा तस् प्रत्ययान्तः भवति तत्र किमुच्यते, तसन्तयोः एतयोः, नाम कयोः? मुखपार्श्वयोः। यौ मुखपार्श्वशब्दौ तसन्तौ वर्तेते, तयोः अन्त्यस्य लोपः चाच्छः, नाम तयोः अन्त्यः यः वर्तते तयोः लोपः भवति। चाच्छः, चकाराच्च छप्रत्ययः अपि तत्र भवति इति। सम्यक्। अतः प्रकृते रूपद्वयं साधनीयं। किं? मुखतीयं पार्श्वतीयम् इति। तर्हि तत्र मुखतः भवः इति अथवा मुखतः जातम् इति उदाहरणं तत्र ग्राह्यं। तत्र मुख इत्यस्मात् शब्दात् तस् प्रत्ययः भवति, मुखतः इति अव्ययं भवति। पार्श्व इति शब्दादपि तस् प्रत्ययः पार्श्वतः तदपि अव्ययं भवति। एवं खलु? अतः तत्र मुख तस् पार्श्वतस् इति शब्दः भवति उभयत्रापि मूलशब्दः। तत्र प्रकृतगणसूत्रेण अन्त्यस्य लोपः क्रियते। उभयत्रापि अन्त्यः कः वर्तते? सकारः वर्तते। मुखतस् इत्यत्र सकारः, पार्श्वतस् इत्यत्रापि सकारः वर्तते। तस्य अन्त्यस्य सकारस्य लोपः क्रियते। अतः मुखत पार्श्वत इति लभ्यते। छप्रत्ययः अपि भवति। मुखत छ पार्श्वत छ, छस्य ई आदेशः। मुखत ईय पार्श्वत ईय इत्यवस्थायां यस्य चैतन्येन तकारात् परतः यः अकारः तस्य लोपः क्रियते। मुखत ईय मुखतीय, पार्श्वत ईय पार्श्वतीय इति रूपं तत्र सिद्धं भवति। सुप्रत्ययः अं पूर्वरूपं कृत्वा मुखतीयं पार्श्वतीयम् इति तत्र रूपं सिद्धं भवति। एवं किल? इति अयं विशेषः एतत् सूत्रद्वये भवति।
अग्रे व्याख्यात्रा उक्तम् असम्भवादत्र जनपदस्य इति न सम्बध्यते। नाम जनपदवाचकाः शब्दाः न वर्तन्ते, अतः तस्य प्रकृते सम्बन्धः नास्ति इति उच्यते। भवतु, अस्मिन् विषये अन्येपि विचाराः, अस्मिन् सूत्रे अन्येपि विचाराः अस्माभिः अग्रे पठनीयाः वर्तन्ते। तान् विचारान् वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्य तावत् अत्रैव अयं पाठः उपसंह्रियते। अत्रैव मङ्गलाचरणं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैशिकप्रकरणस्यास्य दशमः एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।